ओम श्री दत्तात्रेय स्तोत्रम श्री दत्तलहरी। ओम ब्रह्मानंदं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। विभुर्नित्यानन्दश्रुतिगणशिरो वेद्यमहिमा यतो जन्माद्यस्य प्रभवति स माया गुणवतः सदाधारः सत्यो जयति पुरुषार्थैकफलदः सदा दत्तात्रेयो विहरति मुदा ज्ञानलहरिः। हरीश ब्रह्माणः पदकमलपूजां विदधतो जगद्रक्षा शिक्षा जननकरणे ते ह्यधिकृताः अभूवन्निद्राद्या हरिदधिपदां देवमुनयः परं तत्त्वं प्रापुः शशिदिनकरौ ज्योतिरमलम् परं ज्योतिर्मूर्ते तव रुचिरतेजः कलरवात् जगद्व्येप्येदानीं तपन शशिताराहुतभुजः महातेजः पुञ्जाः सकलजगदाराध्यचरिताः चरत्येवं लोकान् नतजनमनोभीष्टफलदाः भवान् मायारूपं जगदखिलजीवात्मकमिदम् भवद्रूपं प्राहुर्निखिलनिगमान्तश्रुतिचयाः त्वया सृष्टं चादौ हृतिमविधमेतत्तदधुना प्रभावं ते वेत्तुं प्रभवति जनः को वनितले कृपासिन्धो तावज्जनुरजननस्थाप्य कथिते जगद्रक्षा दीक्षा भवति खलु नो चेत् कथमिदम् अनीहस्याकर्तुस्तव जगति कर्मोपकृतये प्रमाणीकर्तुं वा स्वकृतनिगमार्थानिति मतिः महाविद्यारूपे भगवति निबद्धत्वमुचितम् हृदा वाचा गम्ये परमणि विमुह्यन्ति कवयः अविद्यातेतः किं यदि गुणविहीनोऽपि गुणवान् अविद्यायुक्तोऽयम् इति वदति माया मुषिदधीः भवानादौ यादो नर मृगमुखश्वादिकतनुः विधत्ते लोकानामवनिकृति हेतोरनुयुगम् विशुद्धस्त्वं लीला नरवपुरिदानीमटसिगाम् पवित्रीकर्तुं वा परिजननिवासां गणतलम् जगद्रक्षार्थं वा विचरसि जगत्यात्मजनता परित्राणायाद्यः परमपुरुषो गम्यचरितः मृषा लोको लोको वदति मनुजत्वं तदधुना यया श्रीकृष्णत्वं यदवब्रुवते मूढमतयः महायोगाधीशै रविदितमहायोगचतुरम् कथं जानन्ति त्वां कुटिलमतयो मातृशजनाः तथापि त्वं जाने तव पदयुगाम्भोजभजनात् न चेत् त्वत्पादाब्जस्मृतिविषयवाणी कथमभूत् अपारे संसारे सुतहितकलत्रातिभरणादि उपाधौ मग्नास्तत्तरणकरणोपायरहिताः पतन्ति त्वत्पादाम्बुजयुगलसेवासु विमुखाः नराः पापात्मानः प्रवरनरके शोकनिलये सुधासिन्धौ द्वीपे कनकलतिके कल्पकवने
वितानैर्मुक्ताढ्यैर्नवमणिमये मण्डपवरे अशेषैर्माणिक्यैः खचितहरिपीठेऽब्जकुहरे हुताशारे ध्यायेत्तव परममूर्तिम् निखिलदाम् धराधाराधारे हुतवः पुरेधीशगणपम् विधिम् श्रीशेषौ वानलपवनव्योमानि हृदये यतौ जीवात्मानावधिकमवमत्या प्रविशते विधत्ते जाया त्वम् परकलितवामेन वपुषा सहस्रारे नीरोर्हि सकलशीतांशुललिते सहंसे हंसं यस्फुटमपि भवन्तम् कलयते सुषुम्नावर्तिन्याम् तव चरणपीठेन्दुसुधया अवाप्लुन्तो भित्त्वा ग्रन्थित्रय ममृतरूपो विचरति तवाधारे शक्तिस्थितकमल कर्माद्यभिवृते महापीठे वैश्वानर पुरमरुद्गेहनिलये धराव्योमाकल्पे सुरमुनिमहेन्द्राद्यभिनुतम् महातेजोराशिम् निगमनिलयम् नौमि हृदये भवत्पादाम्भोजम् भवजलधिपोतम् भजति यो महासंसाराब्धिम् तरणि तरतीत्येव निगमः इहामुत्रत्रातुम् तव चरणमेवात्मशरणम् भवेद्धीरो वाहम् कृतिपरमनस्कोऽयमधुना यथा दारुष्वग्निर्निवसति तथा देहनिकरे प्रविश्य त्वम् चैको बहुविध इवाभासितु तथा चलन्नीरे चन्द्रः शतविध इवाभाति गुणतो न चैतच्चन्द्रे स्यान्न शतविधता नापि चपलम् दरिद्रो वा मूढ कठिनहृदयो वापि भवताम् दयापात्रम् स्याच्चेत् भजति महतामप्यधिकताम् न विद्यारूपम् वा न कुलमपि वा कारणमभूत् महत्त्वे सेवैका तव पदयुगाम्भोजकलना न ते कारुण्यम् स्यात् सकलगुणवानप्यगुणवान् भवत्कारुण्यम् स्यादगुणगणपो वोरुगुणवान् यथा पत्यौ रक्ते यदपि च विरक्ते च युवतौ वृथा सौन्दर्यम् स्यात् सकलपि तु अनुग्रहवशात् अनाथे दीने मय्यधिगत भवत्पादशरणे शरण्यब्रह्मण्यप्रथितगुणसिन्धो कुरुदयाम् महातेजो वार्धे स्वसुकृत महिम्नैव सततम् पुरा पुण्यैर्हीनम् पुरुषमुपकुर्वन्ति कृतिनः महाश्वेतद्वीपे मरतरु गणत्यन्तरुचिरे मणेः पीठाम्बोजे नलशशि खगान्तर्निवसितम् गदाचक्राजासी प्रसृतकर्णपद्मम् मुररिपुम् सधन्यस्त्वाम् ध्यायेत् परतरचिदानन्दवपुषम् लसन्मेरो शृङ्गे सुरमणिमये कल्पकतरुः प्रकीर्णे वाग्पीठे रविशशि कराकीर्णजलजे स्थितम् वाचाधीशैर्नुतमनुदिनम् त्वाम् भजति यो भवेद्वानीशानामपि गुरुरजेयो वनितले समुद्यद्बालार्कायुत निभशरीरम् मणिवरम् स्थितम् बीजे मारे त्रिदशपति गोपतिरुचे हृदि त्वाम् यः पश्यन् सुखकरमिति ध्यायति सदा स एवाहम् नूनम् सभति जगन्मोहनकरः निधिर्विश्वेषाम् त्वम् निजचरणपद्मद्वयवताम् शरण्यश्चार्काणाम् चकितहृदयानामभयदः वरेण्यः साधूनाम् वरद इति वा कामितधियाम् भवत्सेवाजन्तो
सुरतरुसमाना न फलति यथा वै पाञ्चाली नटति कुहकेच्छानुशरणम् कुलालेन भ्रान्तम् भ्रमति च सकृच्चक्रमनिशम् तथा विश्वम् सर्वम् वियति मनवश्चानुगुणिताः स्वतन्त्रः को वास्ते वद परसुरेशस्त्रिभुवने त्वया ज्ञप्तो धाता सृजति जगदीशोऽपि हरते हरिपुष्णातीदम् तपति तपनो याति पवनः धराम् साद्रिद्वीपाम् वहति भुजगानामधिपतिः सुराः सर्वे युष्मद्भयपरवशात् बिभ्रति बलिम् स्वयम् मुक्तेः पूर्वम् स्वकृतसुकृतम् माम् नयति चेत् भवासत्त्वम् का वा तव चरणपङ्केरुहरतिः हरेत्पापौघम् न शुभमपि ददातीति च सदा भवन्त्याशाबद्धाः सकलमपि धातुर्वशमहो प्रधानम् वा कर्म स्थितिविलय सर्गे लमिति चेत् जडत्वात् क्षीणत्वात् कथमुचितमेतन्निगदितुम् तयोरीशो नीशे भवति जगदुत्पत्तिविलया वनान्यासन् ब्रह्मास्त्विति वदति शास्त्रम् श्रुतिरपि भवत्सेवा जन्तोर्भवदवहुताशाम् बुधनिभा महामोहध्वान्तप्रतिहतमतेर्दीपकलिका सुधावर्षिण्येषा विहितमनसाम् निर्मलनृणाम् उपाध्याये ब्रह्मप्रवचनविधानेति चतुरा अवज्ञायैर्लोके बहुपरिचितिः प्राकृतमतिः निरस्यापो गाङ्गाः प्रसरति यथा नाल्पतटिनीम् विशुद्ध्यर्थम् तत्त्वम् सकलपुरुषार्थैकफलदम् भवन्तम् हित्वान्यम् भजति गुरुमाशा परवशः निमील्याक्षिद्वन्द्वम् निगमनिरतो निश्चलमनाः प्रकाशन्तम् दृष्ट्या त्रिभुवनमुदम् ज्ञानपरया ललाटेऽधो मुख्या रसजनितदिव्याञ्जनधरम् स्मरेद्यस्त्वाम् योगी निधिसिद्धेरधिपतिः महामाया मन्त्राक्षरकमलपद्मासनयुतम् महानीलच्छायम् मधुमुदितयोगिन्यभिवृतम् दधानम् सद्बोधासित कनकगोक्षीरतिलकम् मुनेयस्त्वाम् पश्येद्भवति सकलादृश्यकतनुः सुधाधारे हेतौ सकलजगताम् स्वर्णकलिते सिताम्भोजे तेजोऽधिकतपनबिभन् श्रुतितनुम् मणिप्रोते पीठे निखिलसुरवृन्दैः परिवृते स्थितम् त्वामारोग्यम् स्मरति हृति तस्यामृतमयम् परत्रा दाता चेद्भवति न दात्यैहिकसुखम् ददात्येतत्सौख्यम् न वितरति चामुष्मिकसुखम् भवत्सेवा जन्तोरिह परसुखप्राभयकरी सुराणामन्येषाम् मनुशरणमात्मैव करोत् जटीवल्की क्वापि क्वचिदपि सभू सुभूषाम्बरभृति क्वचिद्भूत्यालिप्त क्वचिदपि सुगन्धाङ्किततनुः क्वचिद्योगी भोगी क्वचिदपि विरागी विहरसे बहुज्ञानी ज्ञातुम् तव गतिमशक्ताश्च मुनयः विशुद्धम् चैतन्यम् क्वचन जडवत् क्वापि सकला गमज्ञोऽप्यज्ञः स्यात् विहरसि कदाचिद्बहुविधः ऋषिभ्यस्त्वम् तत्त्वम् परममुपदेष्टासि विततम् चरित्रम् ते वेत्तुम् चतुरधिकवक्त्रा न चतुराः मनिर्वा मन्त्रो वा विविधविमलैश्वर्यमपि वा महायोगोष्टाङ्गाभ्यसन विहितो वा त्रिभुवनम् समर्थम् चैकैकम् प्रभवति वशीकर्तुमधिकम्
स्थितम् त्वय्ये वेदम् तव किमुत लोकैकवशता सरस्वत्याधारस्थितमरुदति प्रेरितपराम् नृपोद्धाराम् भित्त्वा रसकमलवासाधिपपुरी परम् तेजोरूपम् सकलभुवना लोकनिरतो भवन्ते संयोगात् परमसमवेतम् मुनिपतिः अपाम् तत्त्वम् हंसम् सकलभवदेवे जलरुहे तडिद्भास्वद्दीप्ति प्रकटदलषट्के सुललिते परम् स्वाधिष्ठाने रुचिरतररूपम् निरुपमम् चितम् ध्यायेत् त्वाम् यो मदनसमरूपो विजयते परीतम् त्वाम् विष्णो हुतवहनमाया विलसिते सरोजे नीलोभे मणिरचितपीठे मणिगृहे महासिद्धे कल्पद्रुमवरतले स्वर्णनिचयात् प्रवर्षद्भिः सस्यात् परमतनुभूतिः मरति यः मरुत्ताराप्राभे कनकरुचिपद्मे श्रुतिमयम् प्रभुम् लोकातीतम् निखिलनिगमा वेद्यचरितम् भजन्ते ये त्वाम् ते सुदृढतरता दाम्यगदृशा चिदानन्दम् मायागुणविरहितम् यान्ति परमम् सुधाशुद्धे व्योम्नि द्रुहिणरमणी बीजलसिते विशुद्धाम् भोजान्ते सुरनरखगाद्यन्तरहितम् भवन्तम् भावोत्थैः कुसुममुखपूजोपकरणैः समर्हल्लोकेना द्वितय परमम् ब्रह्म भजते तटिल्लेखाशोचिद्विदलकमले भाति परमो महामुक्तानाम् गोनलशशि दृशो क्षीणि भवते अशेषश्रोत्रेषु द्विरसजलवानङ्गकणकः श्रुतिप्राणोष्टाङ्गप्रगुणितकालापीठनिलयः क्वचिद्गुह्यम् जिह्वा क्वच्च गुदकमन्यत्र कविता क्वचिद्वागन्यत्र श्रुतिरपरतो लोचनयुगम् समाकर्षन्त्यात्मानमिव बहुभार्या प्रलुभितास्ततो ध्यातुम् स्थातुम् कथमपि न सक्तास्तव पदम् अशक्तोऽहम् स्नातुम् क्षणमपि जपम् कर्तुमपि वदानाभावादेव तिथिजनसपर्याचनकृता कुतो ज्ञानम् ध्यानम् त्वकृतगुरुदेवस्य मम भो भवेदेवैकाशा वसति तव भक्तत्वजनिता अमन्दे मन्दारद्रुमचरसमीपे मणिमये सुखासीनम् पीठे सुरवरमुनीन्द्रातिविनुतम् स्वहृत्पद्मे वापि स्थितमनुदिनम् त्वाम् भजति यः सचेहामुष्मिन्वासकलपूजन पूज्यश्च भवति तृणम् मेरुम् कुर्यात् सुरवरगिरिम् वापि च तृणम् भवत्सामर्थ्यम् वा घटितघटना प्रौढिमतनो इदम् जाने तस्मै पुनरपि न जानन्ति कवयोऽपि अहो युष्मन्माया सकलजनमोहोन्मदकरी नटो भूयो वेषैर्बहुविध इवा भाति गुणिनो यथैको वाकाशो घटमठ गुहा स्वान्तरगतः यथैकम् गाङ्गेयम् कटकमुकुटा व्याकृतिवशात् तथा दत्तात्रेयत्वमपि बहुरूप त्रिभुवनम् सहस्रांशुप्राब्जे सुरतरुसमाढ्येऽधिकतरे विमाने हंसाख्ये स्थितममृतनीहारवपुषम् परीतम् त्वाम् ध्यायेद्यदरज समारूढमणिलौ अशेषैराज्ञायाम् भवति खचरो व्योमगमनैः स्थितम् मूलाधारे कनकरुचिराङ्गम् हुतभुजः शिखाभिप्रख्याभिवृतमखिल तेजोरसघटम् धरन्तम् भ्रूमध्ये प्रसृतनयनः पश्यति च यः
परं त्वां सत्यं स्यादखिलरस विद्याति निपुणः शिरः प्रान्तभ्रातायत कुटिलबालार्कमतुलम् प्रदीप्तस्वर्णाढ्या ऋणशतलसत्कुण्डलधरम् मरुत्पुत्रम् लङ्काधिपतनुज नाशोद्यतकरम् स्मरेद्यस्त्वाम् यत्नात् सकलभय भूतापहरणे गरुत्मन्तम् चञ्चच्चलकनकपक्षद्वययुतम् सुधाकुम्भोद्भास्वत्करमखिल लोकाभिगमनम् अचिन्त्यम् वेदैस्त्वाम् परममुनिनाथम् स्मरति यः सदक्षोऽसौ वादी कपटविषयजन्तुप्रहरणे स्मृतिम् नन्दम् तम् यो मनुजमुपतिष्ठत्यतिबलात् कृताशामिथ्याद्यात् प्रणतजनमन्दार भवता अदत्ते दत्तत्वादमलतर चिद्गम्य विभवात् सदा दत्तात्रेयो भजसि भजतामिष्टफलदः विधिम् विष्णुम् मायाम् शृणिमदनयोनिम् दिनकरम् मिलित्वानङ्गेनानल युवतियुक्ताम् जपति यः तराख्यामख्येयाम् निखिल निगमाढ्यामखिलदाम् ससम्पद्भिर्देवाधिपविभवयुक्तो विहरति परामायावाणी मदनकमलाबीजसहितम् मनुम् प्रत्येकम् ते जपति सततम् निश्चलधिया यतामेत्यैश्वर्या श्रुतसकलविद्या निपुणताम् वशित्वम् ब्रह्मैक्यम् स्वपिति यदि यायात् परमुनेः अविज्ञानम् किञ्चित्तव जगति नास्ति प्रभवितुः तदा विज्ञातोऽहम् यदपि सकले ज्ञेन भवता अदृष्टम् मन्येऽहम् प्रतिभटमविज्ञानकरणे मुने दत्तात्रेय प्रकुरु मयि कारुण्यमतुलम् भवत्पादाम्भोजद्वयशुभ रसास्वादचतुरम् भ्रमद्भृङ्गीशम् खायित हृदयवृत्तिम् कलय माम् अनाधाराधाराश्रित सुरतरो तावकजने मुने कारुण्याब्धे प्रकुरु मयि सम्पत्प्रकटनम् वदन्त्येके पार्थम् तव गतिमनेकार्थहरिणीम् अजानन्तो ज्ञेयामनधिगत तत्त्वार्थमतयः महायोगिम् लोके झटति कृते त्वम् धृतवपुस्तदा नो चेद्भक्तः स्वजनपरिरक्षा कथमहो स्मृतस्त्वच्छिष्यो वा जगति कृतवीर्यस्य तनयः अर्जुनो राजा चोराद्भयमहिभयम् वृश्चिकभयम् हिनस्त्याजौ शत्रूदितमपि भयम् चेति गदितम् भयेयुस्त्वच्छिष्या किमुत कृतचोराधिकभयाः पदानाम् सेव्यो वा न भवसि यदा किञ्चन नृणाम् प्रियः साधूनाम् त्वम् तव च सुहृदस्तेऽपि सुजनाः मयि त्वार्ते दीने जननमरणाद्यैः कुरु दयाम् दयावान् को वा मे भ्रमनिगड निर्मोचनविधौ यथा माता पुत्रम् सकलगुणहीनम् च कुटिलम् प्रपुष्णात्यन्नाद्यैरनुदिनमतीवादरहिता तथा त्वम् लोकानाम् मम च पितरा वित्यभिमतम् ततस्रातुम् दातुम् फलमभिमतम् चार्हसि विभो जडम् वाचाधीशम् सुधियमपि मूकम् च कुरुषे तवेश्वाशाम् यान्तम् यदि च पुरुषे दृष्टिवसतेः अकर्तुम् कर्तुम् वान्यदपि परिकर्तुम् च मनुजः तदा सर्वम् कुर्याः क्वचन किमसाध्यम् त्रिभुवने पुमान्यो वै युष्मच्चरण परिचर्याकृतिपरो महालापास्तानाशनशयनपानानि कुरुते स वै धन्यो लोके सकलजगदाराध्यजनिमा अहो भाग्यम् तस्य
गणितयशसः कोऽपि न भजेत् प्रसादत्ते यस्मिन् प्रबलतरदारिद्र्यविभवः स यायादिन्द्रत्वम् सकलसुरनारी परिवृतः तवोपेक्षायास्मिन् भवति ससुराणामधिपतिः परत्र ह्यत्यन्तम् प्रवहितमहैश्वर्यविभवः सदा मन्त्रैर्जाप्यः पुनरपि मनूनेव जपति स्वयं तन्त्रध्येयो यदपि कुरुते तन्त्रनिचयम् सदा ब्रह्मानन्दामृत जलधिकेलीकलिदधीः सभूतेर्भूयस्या भवतु भगवन्नः कुरुदयाम् तुरीयाग्निश्चेतद्युतिदिनकृतैः मुनिगणैः महाविद्याखण्डैः परियुतमहानुष्टुभमनो चतुर्भिश्चक्राजाम् कुशगणधरम् सामि युवतिम् नृसिंहम् त्वद्रूपम् भजति स पुमर्थैकनिलयः मुनेते माणिक्यप्रवरखचिते हेममकुटे पुराकल्पध्वंसे परिकलितसूर्यापररुचः वसन्त्यस्मिन्नूनम् न हि यदि तदा भूतमुनयोः न विद्यन्ते लोकाः प्रखरतिमिरान्तैकचतुराः अहो योगिन्नानामणि खचित भावाक्तमकुटाः शिखाग्रालम् विण्यत्रिकतलमसौ रत्नशिखरात् महामेरोर्लीलाम् कलयति सदा यामकलिताम् शरौत्सौदामिन्या कटकवर तेजोमयतनो सुविज्ञातम् लोकैरनवधि सदा देशनपरैः सुधाखण्डम् लब्ध्वा तव निबिड भावाङ्कमरणम् द्वितीयम् सोमेन्दुस्फुटमकुटत कान्तमनघम् महामूर्तिर्ज्योत्स्ना हरति न तद्दारिद्र्यतिमिरम् धृतम् पुण्ड्रम् मात्रा त्रितयरुचिरम् साक्षरमिदम् सहस्रारे हंसै स्थितपरमहंसा जिगमिषो अहन्ति पादाब्जद्वयसरलालाक्षरसपदम् पराशक्तेश्च द्रोपलरचित सोपानपदवी श्रयेते हैमन्ते तरुविमलपत्रे मधुकरौ शुभम् मर्माम् भोजे स्थितमिति सुचित्रम् शमनिधे कठोरेन्दुप्रांशुप्रवरनिकरी भूततिमिरम् सुधांशुर्भावाक्तो मुकुलयति विद्युच्चवलयम् तमोभिर्भूकाली गृहमिदमनुजृम्भितमिति त्वदीये नेत्राब्जे कमलसदना जृम्भितवती सदा सुज्ञाने नाविशति सदया क्षिप्रसरति प्रभो यस्मिन् स्यात्ते ध्रुवमतिधनोऽयम् मुनिपते यदा योगिन्नीषद्वलिरतिल सत्कारदृशः उरूपान्ते नीलाली उदरयुगाली कञ्चदळयोः वरम् कारायेते कनककमकरी कुण्डलयुगे कटाक्षौ चाम्पेयस्तव कविचरन्ताविवरौ त्रयी विद्यारूपस्त्रितनु रहिमांशुः प्रतिदिनम् श्रुतौ भावाक्केचिद्विधमकरी कुण्डलपदः मिलित्वात्मायम् ते घनतरमुपाधिद्वयमपि व्यनक्ति श्रीकारे निखिलजगदुद्दीपकमने कपोलौ यौष्माकौ फुटमुकुरबिम्बप्रतिभटौ वृषम् सङ्घर्षित्वात् प्रतिदिन समारोपितरुचौ निजाकान्तिर्नित्या कनकनिकषोऽत्यन्तमहिमा त्वदीयो नीचैव प्रचुरतरकान्तिस्तव मुने मुखेन्दुम् दृष्ट्वा ते यदि विशति राहुः प्रतिभयात् शशीवक्त्रम् प्राप्य द्विगुणितफलानाम् निधिरभूत् द्विजानाम् राजत्वम् प्रकटितमते दत्तशरणी बलेनाहो स्वामिन् कथमपि च लभ्यो हि महिमा
तवायम् बिम्बोष्ठश्चुबक सहितो विद्रुमलता समाक्षिप्तातिर्यज्ञति बहुपदम् स्यात्फलयुगम् व्रजे तत्साम्यम् तन्निहितमुत वा पल्लवदलम् यदि स्यात्तेनारस्तुलयितुमहो संयमिपते भवद्वाणी श्रेणीम् श्रवणपुटसौख्यप्रकरणीम् विजेतुम् वाक् श्रुत्वा स्वयमुत विदित्वाहमिति भाक् अशक्ताम् तेऽत्यन्तम् फणिललित जिह्वाग्रमिषतः प्रविष्टावक्रान्तम् सितमणिविलसद्विद्रुमगृहम् तवावृत्ता रेखा त्रयविलसिता कम्बरभवत् शराणामाधार कथमभवते तन्न यति चेत् अथे मामूदेहात्विह कविहराद्याकृतिधराम् तदा नो चेद्वेद तृतयकलिताम् वापि गणये महानन्तश्चासीत् विषधरवरो वासुकिरसौ निबर्हन्तौ मर्त्याधिकभयकरत्वम् गणयताम् भुजाकारौ स्वीयौ तव तु भुजसत्त्वम् विदधताम् मुने भूतौ स्निग्धौ सपदि वरदौ चाभयकरौ मुने गङ्गास्रोतो मरवर गिरिप्रास्थफलके प्रसादे स्वर्णाढ्ये प्रभव भवदुद्भागलुलितम् त्रिसूत्रम् सुस्निग्धम् धवलमुपवीतम् कलयते महायोगिन्मूर्तित्रयमपि विलीनम् ततथवा प्रसिद्धस्वर्णादिर्विबुधवाचो वितरणात् प्रशस्तौ तौ शस्तावखिलपुरुषार्थप्रकरणात् जनानाम् पादाब्जद्वितयमधिकम् प्रेम भजताम् मुनीन्द्रत्रैलोक्याद्भुतगण मणिक्षीरजलधे यम् रोम्णाम् राजिर्विलसति महानाभिसरसः प्रवृत्ताकुल्येव प्रतिपतित भङ्ग्यस्त्रिवलयः नवालेखालोकत्रय विभजनार्थे विरचिता मुने दत्तात्रेयत्वदुदर विलग्ना विलसिता ध्रुवम् शम्मामौञ्जी तृतयवलिरेखा वरतनो रुरुक्षो प्रासादम् स्वशय हृदयाख्यम् तव हरे महालक्ष्म्याश्चत्कनकमय सोपानपदवी न चेन्नाभिकुण्डे पुरिचिदुपलब्धा परिदया प्रवृत्तावूरूते लसदुदर लोकप्रजधृतिः धृता सा कुर्वीन्द्र स्फुटपटुकरौ सम्प्रकटितौ कटौ विस्तारौ यत्कटकफलकौ ताविव मुने महायोगिन् विश्वम्भर इति च नूनम् त्वमधिसूः कृपालो विश्वेश त्रिभुवनतले ते प्रमितितो दिवारात्रौ स्थानम् मिलति वपुषो जानुयुगलम् अभक्तानित्येतत्कथितमभियुक्तैः समतनोः प्रदुष्यन्ते सम्प्रत्यपि तदिदमर्थम् हि सुदृढम् जगन्मूलम् दृष्ट्वा सकलजगताम् सर्वकुशलो भवेज्जङ्घे लक्ष्मीकृतसमसरस्य प्रकुरुते प्रकृष्टौ तौ वीरौ भ्रमयिति विलक्ष्योऽल्पगुणवान् मुने तेनानङ्गस्तवतु विमुखो लक्षणवतः नराणाम् नानार्थप्रदर सगुडित्वम् च दधतो मुने गुल्फौ गूढौ तव चरणपुष्टौ प्रकटितौ घटावृत्तिर्नार्योरिव सकलकौ वृत्तरुचिरौ विराजेते तेजो निकरकवितायाम् सुवपुषा सदाधारम् युष्मत्प्रपद मतिपूज्यम् सुरुचिरम् ध्रुवात्मानम् मत्वा जितमिति सदा कच्छपपतिः विवेशादौ भूमेर्यदि तदिदमेकम् स्मयकरम् त्विदानीम् तज्जातिर्मुकुलितशिरश्चाभवदोः त्विदानीम् तज्जातिर्मुकुलितशिरश्चाभवदहो
मया दत्तम् किञ्चिन्न यदि कलितम् वासवमहम् तदारोचिर्जानम् जननमपि पङ्कप्रकटिनम् प्रविश्येत्यायोज्यम् न चलति यत्तत्त्वदभिया पदम् ते तु श्रीदम् सकलसमये श्रीनिलयनम् मुने ते पादाब्जम् नवममृतपादोद्भवमहो श्रितः सौन्दर्यम् तत्पशुपतिशिरोब्जम् हिमकरः निवृत्तम् स्वस्याङ्कम् भजति भवदेकात्मपुरुषाः कथम् ब्रह्मागारे परमपुरुषाणाम् घ्रिभजना न चित्रम् ते पादौ विवरत इति प्रार्थितफलम् विधिम् श्रीशम् रक्षा कलुष विपदम् दृश्यमतुलम् स्मरान्तः श्रीगङ्गाधर चरण शङ्खाम्बुजसुर ध्रुमम् चञ्चद्भावा नत जनपदानन्दकलनात् त्रिखण्डैः श्रीविद्या मनुवरभ वैर्भावकरिपो विवृद्धस्ते मन्त्रो विषवदति यो ज्योतिरमलम् षडर्ना चन्द्रार्कप्रकररुचि तन्मे प्रभवताम् सदा ज्ञानानन्दम् युवति निर्मयम् लोचनपदम् समुन्मीलद्भानुप्रकररुचिवाग्बीजममलम् मरुत्वद्गोपाभाम् मदनलिप माधारकमले हृदाब्जे शक्ताख्यम् सितकरकराभम् शिरसिजे सरोजे त्वाम् ध्यायेत् सकलपुरुषार्थान् सलभते चिदंशत्वाद्रूपम् किमपि सवितुर्मण्डलगतम् वरेण्यम् भर्गो वै त्रिविध तनुदेवस्य वपुषी मुने धीमाह्या सद्धरिरपि धियो यो न इतरत् प्रचोदायास्तत्त्वम् स्थितिलयसृजत्वम् मुनिपते हरिस्तन्तुः प्रोतः सदसि शिखरे शुभ्रकपटो जगन्मूलस्थाणुस्त्वमिति सुभवस्पन्दमुनिभिः ज्वरीभिः स्वर्णाढ्यः पवनः ततद्बिन्दुनिकरैः जरासक्ताञ्जाहि रुचिरमभिषिक्तस्थित इव दुराचारो जारश्च फलमतिराजः परवशः परद्रव्याकाङ्क्षी बहुजनविरोधी च सततम् तदा चाहम् पूरस्तव पदयुगे स्पर्शवशतो ह्ययः कण्ठस्वर्णम् भवति हि यदा सिद्धसरतिः परिक्रान्ता देशा बहुधरधनस्यार्जनधिया कुलाचारम् हित्वा कुमति नृपसेवापि च कृता विधायासौ भ्रान्त किमपि न च लब्धम् तु वपुषा श्रितम् त्वत्पादाब्जम् श्रितमनुजमन्दारमधुना त्वदीयो मे देहस्त्वमपि पितरो भ्रातृसुहृदयः त्वमेव ब्रह्मण्मेव सुतहितगृहक्षेत्रनिवहाः त्वमेव प्राणो मे धनमपि मपत्वात्तव पदम् न जाने मय्येव स्थिततर मुहुर्मीयमधुना नमस्ते तारायामृतजलधि धाम्नेऽधिमहसे नमस्ते ब्रह्माद्यैः मुनिसुरवरैः क्लृप्तमनसे नमस्ते यन्नारायण मुनिविलासाय भवते मनूनाम् कोटीनाम् अचलगणितानाम् च पतये नमस्ते देवैरप्यविदित महिम्नेति यशसे नमस्ते दिक्पाल प्रकटमुकुटालङ्कृतपदे नमस्ते तेजस्विन्नतमनुजमन्दारवपुषे नमस्ते दत्तात्रेयाकृति हरिहराजाय महते नमो दत्तात्रेयाकृति हरिहराजाय महते नमस्ते पापौघाचल वितति संहारपतये नमस्ते दारिद्र्यव्यथित जनदैवान्तनिलये नमस्ते रोगार्ताणमनुज दिव्यौषधिदृशे नमस्ते दैवम् मे नहि नहि जगत्याम् तव पदम् असौ दत्तात्रेयस्तुति युतकृति ज्ञानलहरी सुधाधारा पूराखिल निगमसारानुपठताम्
श्रुतिश्रीविद्यायुर्विभव धनधान्यामृतचयम् ददात्येवात्यन्तम्